सर्वे संस्कृत संस्कृति संरक्षकाः विद्वद्गौरेयाः सारस्वतोपासकाः संस्कृतरसिकाश्च सादरं वन्दनम्। प्राचीने भारते संस्कृत संरक्षण क्षेत्रे प्रसिद्धेषु विश्वविद्यालयेषु एकतमं वल्लभी विद्यापीठं गुर्जर स्थितम्। परन्तु ज्ञाननिर्झरीयम् अधुनापि प्रवहति गुर्जरे सोमतीर्थे पवित्रक्षेत्रे। किंच लीलासागरकेशवः सुखकरः तीर्थे प्रभासे मुदा लीलाताण्डवपण्डितश्च जलधेर्नीरैः समाराध्यते। वेलालोलसत्समुद्रगभीरो गर्जंश्च द्वारे स्थितो भाति श्रीयुत सोमनाथ इति पुतो विश्वविद्यालयः। हरेश्च हरश्च इति उभयोः दिव्याशीर्निश्रायां सुस्थितः श्री सोमनाथ संस्कृत विश्वविद्यालयः संस्कृतेः संस्कृतस्य च संरक्षणाय कटिबद्धः गुर्जरस्थितः एकमात्रं संस्कृत विश्वविद्यालयः। अस्माकं शैक्षणिक वर्षारंभे साक्षात्कार धारायां तृतीयायां धारायां मान्यः कुलपति महोदयः सुकांत कुमार सेनापति महोदयः अहं शैक्षिक अधिकारी श्री सोमनाथ संस्कृत विश्वविद्यालयः मान्यानां कुलपति महोदयानां हार्दं स्वागतं कुर्वे। अत्र भवद्भिः मान्यवर्यैः कुलपतिवर्यैः 22 वर्षपर्यन्तम् अविरतम् अद्वैत वेदान्तः पाठितः। 22 छात्राः अमूल्य मार्गदर्शनेन विद्यावारिधि पदवीं प्राप्ताः। कुलपतिवर्याः राष्ट्रीय शैक्षणिक अनुसंधानम् एवं प्रशिक्षण परिषद NCERT इत्यत्र संस्कृतं संस्कृत माध्यमेन इति कार्यक्रमे राष्ट्रीय संयुक्त संयोजक रूपेण सेवारताः आसन्। कर्मचारी नियोग विभागे अध्यक्षं सेवितं। केंद्रीय संस्कृत विश्वविद्यालये परीक्षा नियामक रूपेण, वित्ताधिकारी रूपेण, अनुसंधान विभागे निदेशक रूपेण, दूरवर्ती शिक्षा विभागे निदेशक रूपेण, पुनश्च प्रबंधन समिति एग्जीक्यूटिव काउंसिल इत्यत्रापि सेवारताः आसन्। केंद्रीय संस्कृत विश्वविद्यालयस्य अगरतला नगरस्थे परिसरे एकलव्य परिसरे निदेशक रूपेण सेवा समापजिता। BHU इत्यादिषु विश्वप्रसिद्धेषु विश्वविद्यालयेषु अध्ययन समितौ सेवारताः सन्ति। भारतीय दर्शनशास्त्रम् इति विषयम् अवलम्ब्य 15 ग्रन्थाः लेखिनी मंडिताः। नाना संगोष्ठ्यादिषु 8,100 शोधपत्राणि प्रस्तुतानि। पुनश्च 10 अंतरराष्ट्रीय संगोष्ठ्यादिषु स्वज्ञानवैभवं विकीर्णम्। श्री सोमनाथ संस्कृत विश्वविद्यालये अगस्त मासतः सेवारताः सन्ति। एवं अत्र भवतां कार्यं संवीक्ष्य नूनं समलंकर्तुं शक्यते। शोभाढ्या प्रतिभा सदाचरणगा वाणीमिता माधुरी कौशल्यं प्रतिकूलकन्दन परं ज्ञानाञ्जने तत्परः। वार्धक्यं शरीरे विभाति न कृतो भाति सुकान्तः सदा। शास्ति शिक्षण संकुले कुलपतिः सेनापतिः कान्तिमान्। शास्ति शिक्षण संकुले कुलपतिः सेनापतिः कान्तिमान्। अत्र अस्माकं साक्षात्कार धारायां पुनः अहम् अत्र भवतां हार्दं स्वागतं कुर्वे। नूतन शैक्षणिक वर्षे अस्माकं काश्चन जिज्ञासाः सन्ति। ताः जिज्ञासाः प्रश्नरूपेण अहं प्रस्तौमि। अवश्यं। प्रायः नूतनं स्थानं प्राप्य कार्यकर्तॄणां काचित् दृष्टिः वर्तते, विना विचारेण मन्दोपि न प्रवर्तते इति प्रसिद्धम् आभाणकमपि अत्र प्रमाणं भवति। तर्हि अत्र भवन्तः अगस्त मासतः श्री सोमनाथ संस्कृत विश्वविद्यालये कार्यरताः सन्ति। वयमपि पश्यामः यद् भूरि प्रयत्नरताः। तद् अस्माकं प्रथमा जिज्ञासा एवमेव यद् श्री सोमनाथ संस्कृत विश्वविद्यालयं केन्द्रीकृत्य अत्र भवतां का दृष्टिः? साधु प्रश्नः। मंगलवर्धन्ये भवता श्री सोमनाथ संस्कृत विश्वविद्यालयस्य विषये मम केयं भावना इति जिज्ञासा कृता। अहं संस्कृतस्य विद्यार्थी। संस्कृत क्षेत्रम् आधारीकृत्य मम संस्कृत यात्रा
मया आरब्धा तस्यां यात्रायाम् इदानीं सोमनाथपर्यन्तं यात्रा मया कृता। तस्मिन् क्रमे अत्र यदा अहं कुलपतिरूपेण चितः गुर्जरसर्वकारेण तदा अहम् आनन्दतुन्दिलः अभवम्, यतः एकस्य संस्कृतविश्वविद्यालयस्य सेवा मया करणीया। स च संस्कृतविश्वविद्यालयः भारतविद्यमानेषु 18 संस्कृतविश्वविद्यालयेषु विलक्षणः। वैलक्षण्यम् अस्य विश्वविद्यालयस्य इदमेव यत् विश्वविद्यालयः अस्माकम् आदर्शभूतस्य भारतराष्ट्रनायकस्य गुर्जर भूमिसूतस्य भारतगौरवस्य तदानीन्तन गुर्जरराज्य मुख्यमन्त्रिणः नरेन्द्रभाई मोदीवर्यस्य मानसपुत्ररूपेण सङ्कल्पितः। षडोत्तरद्विशततमे वर्षे अयं विश्वविद्यालयः प्रभासक्षेत्रस्य पुण्यभूमितः तपस्विनां मोदीवर्याणां मुखतः उद्घोषितः अत्र संस्कृतविश्वविद्यालयः भवेत् इति। विश्वविद्यालयस्य प्रतिष्ठायां किं प्रयोजनं शक्ष्यते राज्यस्य अथवा राष्ट्रस्य इत्युक्ते भारतीयज्ञानपरम्परायाः संवर्धनं, ऋषिविद्यायाः प्रचारप्रसारः, भारतीयसंस्कृतेः प्रतिष्ठा, राष्ट्रस्य विकासे संस्कृतस्य योगदानम् अस्य विश्वविद्यालयस्य कार्यं भविष्यति। एतदतिरिच्य सुनागरिकनिर्माणम् अस्य विश्वविद्यालयस्य मुख्यं कार्यं भवेत् इति प्रधानमन्त्रीमहोदयस्य मोदीमहोदयस्य चिन्तनम् आसीत्। यदा अहं श्रुतवान् अत्र मम परिणामः यदा मया ज्ञातः सर्वकारपक्षतः, तदा अविचिन्त्य अहमत्र सेवार्थं समुपस्थितः। अस्य विश्वविद्यालयस्य परिसरं दृष्ट्वा, परिसरे कार्यरतान् मित्राणि दृष्ट्वा अहं नितराम् आनन्दम् अनुभूतवान्। अतः अत्र विश्वविद्यालयस्य विषये मम गौरवभावना एतदेव अस्ति यत् वयम् अनेन विश्वविद्यालयेन न केवलं भारतीयसंस्कृतेः, भारतीयज्ञानपरम्परायाः, ऋषिविद्यायाः प्रचारप्रसारं कुर्मः, अपि तु अस्माकं राष्ट्रस्य यद् गौरवं तस्यापि आविश्वं प्रचारप्रसारं कुर्मः इति मम चिन्तनम्। गुरवः सत्यं खलु। अस्माकम् आगामि प्रश्नस्य अपि समाधानम् अत्रैव भवद्भिः प्रदत्तमेव, परन्तु तथापि यदा अग्रे किमपि यदा वक्तव्यं स्यात् चेत् अतः अहं पृच्छामि। यदा बहुवर्षपर्यन्तम् अत्र भवन्तः देहली मध्ये एव कार्यरताः आसन्, प्रथमवारं गुर्जरराज्यं तु कार्यक्षेत्ररूपेण अधुना एव वर्तते। अतः नूतनं राज्यं, नूतनाः कर्मचारिणः, अधिकारिणः, नूतनं क्षेत्रम्, अपि च कार्यप्रबन्धने भाषा अपि प्रायः गुर्जरभाषा एव। अन्ये जनाः वर्तन्ते, स्थानिकाः अत्र सन्ति, तेषां व्यवहारः अपि आवश्यकः भवति। अतः सर्वमपि नूतनं। तर्हि देहलीं त्यक्त्वा अत्र आगमनस्य यदा समाचारः ज्ञातवन्तः तदा को विचारः विहितः? साधु प्रश्नः भवता पृष्टः। वस्तुतः वयं भारतीयाः, यद्यपि जन्मना अहम् उत्कलीयः, मम जन्मस्थानम् उत्कलं जगन्नाथक्षेत्रं, तथापि मम कर्मक्षेत्रं भारतं। भारते तत्रापि किमुच्यते मेट्रोपोलिटन् सिटी देहली, महानगरे मया कार्यम् आरब्धं, संस्कृतकार्यं 93तमे वर्षे। अतः मम कृते यदा अहं केन्द्रीयसंस्थायां प्रविष्टः तदानीं मम मनः स्थिरं यत् भारते यत्र कुत्रापि मया संस्कृतसेवार्थं गन्तव्यमेव, तदर्थम् अहं सिद्धो स्याम् सर्वदा। अतः केन्द्रीयसंस्कृतविश्वविद्यालये देहल्यां, कर्नाटक शृङ्गेरी राजीवगान्धीपरिसरे, पुर्यां श्रीसदाशिवपरिसरे दर्शनशास्त्राणि अहं पाठितवान्। तदनु पुनः देहल्यां NCERT मध्ये संस्कृतमाध्यमेन इति भाषाशिक्षणं संस्कृतशिक्षकाणां कृते कारितवान्। अतः मम कृते किमपि स्थानं नूतनं नास्ति, स्वदेशभुवनत्रयम् इति अस्माकं संस्कृतिः अस्ति। अतः स्वदेशे यदा भुवनत्रये स्थिताः जनाः अपि आत्मीयाः एव भवन्ति, नूतनाः न भवन्ति इति मम भावना एषा अस्ति। अतः यदा अहं गुर्जरराज्यं प्राप्तवान्, गुर्जरराज्यस्य या संस्कृति, या भाषा, ये जनाः सन्ति ते अत्यन्तम् उत्तमाः सन्ति। नाम भाषा मधुरा वर्तते, संस्कृतिनिष्ठा वर्तते, संस्कृतनिष्ठा सा भाषा वर्तते। पुनः जनाः अपि अत्यन्त परस्परं भावयन्तः इति भावनया आत्मीयरूपेण व्यवहारं कुर्वन्ति, परोपकारिणः सन्ति। सेवाभावना, भावितान्तकरणाः गुर्जरभूमि मध्ये ये जाताः जनाः ते सन्ति इति मम इदानीम् अत्र आगत्य अनुभवः अस्ति। अपि च अत्र सेवाकरणतः पूर्वम् अहं गुर्जरराज्यं
नवति यदा छात्रः अहम् आसम् आचार्य अन्तिमपरीक्षा मम समाप्ता शोधकार्यप्रवेशार्थं कश्चन कालः लब्धः तदानीं संस्कृतभाषायाः प्रचारप्रसारार्थम् अहम् आदौ गुर्जरराज्यमेव आगतवान् तदपि भावनगर भरूच इति क्षेत्रं तत्र अहं बरोडरा मध्ये 15 दिनानि भरूच मध्ये 15 दिनानि संस्कृतसम्भाषणवर्गान् चालितवान् तदानीं गुजरात् जनैः सह मम कश्चन आत्मीयसम्बन्धः यथा पूर्वजन्मकृत पुण्यसम्बन्धः कश्चन अस्ति इति मया तदानीमपि अनुभूतं किं वक्तव्यम् इदानीं प्रौढावस्थायाम् अतः एतत् अपि च कार्यसाधनविषये भारतीयभाषा परस्परं सर्वे सम्बन्धाः सन्ति संस्कृतभाषा ज्ञानं मम अस्ति इत्यतः भारतीया या कापि भाषा मम कृते सुलभा भवति यतोहि अहं दक्षिणे अध्ययनं कृतवान् तिरुपतौ तत्र तेलुगुभाषा मया 3 मासेषु अभ्यस्ता कर्णाटके वर्षचतुष्टयम् अध्यापनसेवाकार्यं कृतवान् शृङ्गगिरौ कन्नडभाषामपि व्यवहरामि बङ्गराज्ये त्रिपुराराज्ये सार्ध एकवर्षपर्यन्तं निदेशकरूपेण कार्यं कृतवान् बङ्गभाषां ज्ञातवान् अतः तत्र यदा संस्कृतज्ञानम् अयं विशेषः यदि संस्कृतं सम्यक् कश्चित् जानाति स सर्वां भारतीयभाषाम् अनायासेन ज्ञातुं शक्नोति तत्र इच्छाशक्तेः आवश्यकता अस्ति अतः मम भाषाविषये काठिन्यं नास्ति नूतनजनैः सह कार्यसम्पादने काठिन्यं नास्ति एते सर्वे मम स्वजनाः एव सन्ति अतः सत्यं खलु संस्कृतभाषा सर्वासां भाषाणां जननी इति सत्यं खलु वक्तुं शक्यते यतोहि अत्र भवतामेव उदाहरणं पुनश्च वसुधैव कुटुम्बकं यादृशी भावना अपि वरीवर्ति इति द्रष्टुं शक्यते अस्माकम् अग्रिमः प्रश्नः श्री सोमनाथ संस्कृत विश्वविद्यालये अत्र भवन्तः कार्यरताः सन्ति अत्र आगत्य को विशेषानुभवः संस्कृत विश्वविद्यालयः विषये विशेष अनुभवः नाम मम अयं विश्वविद्यालयः मम कृते नूतनः अत्र शास्त्रीयपरम्पराम् आधृत्य शिक्षा प्रवचन स्वाध्याय प्रवचनादिकं चलति परन्तु शिक्षण कस्यापि विश्वविद्यालयस्य मर्यादा अथवा प्रतिष्ठा अंशत्रयं स्वीकृत्य भवति प्रथम अंश स्वाध्यायः द्वितीय अंश शिक्षा तृतीय अंशः अनुसंधान शोध स्वाध्यायस्तु व्यक्तिगत एव भवति अतएव वेदे उक्तं स्वाध्यायान्मा प्रमदः स्वाध्यायो अध्येतव्यः इति उपदेशवचनानि वैदिकऋषीणां वर्तते अतः अत्र विद्यमानाः सर्वेपि ऋषिकुमाराः जिज्ञासवच्छात्राः स्वाध्यायं कुर्वन्तेव तिष्ठन्ति द्वितीय अंशः वर्तते शिक्षा या च शिक्षा शिक्षकं पाठ्यक्रमं च आधारीकृत्य प्रवर्तते अत्र मया आगत्य दृष्टं शिक्षकाः अपि अत्यन्त व्युत्पन्नाः विद्वांसः विद्या विनय गुणसम्पन्नाः सन्ति जिज्ञासवश्च सन्ति अतः पाठ्यक्रमः अपि यः अत्र चलति शास्त्रीयविषयेषु व्याकरणं साहित्यं दर्शनं ज्योतिषं पुराणम् अनन्तरं बीएड इति इंटिग्रेटेड बीएड चलति तद् यथा योग्यं पाठ्यक्रमाः अत्र प्रवर्तन्ते अतः पाठ्यक्रमः अपि समयानुगुणमेव वर्तते अत्र अद्यतनसमाजः यादृशम् इच्छति तादृशमेव पाठ्यक्रमः अत्र प्रवर्तते इति पाठ्यक्रमः अपि योग्यः पाठ्यक्रमः प्रचलति अतः शिक्षकः यदि योग्यः पाठ्यक्रमः यदि समयानुकूलः समाजानुकूलः अपेक्षानुकूलः तदानीं शिक्षा अपि सफला अतः शिक्षादानं यत् अत्र प्रवर्तते तदपि सफलमेव पुनः अनुसन्धानविषये यदा अहं चिन्तितवान् दृष्टवान् अत्र रिसर्च् पब्लिकेशन् इत्यादि विषये तत्रापि मया गुणवत्ता काचित् परिलक्षिता गुणवत्ता अनया दृष्ट्या अहं वदामि सामान्यतः विश्वविद्यालये किमपि प्रकाशनीयमिति चिन्तयन्ति कश्चित् कामपि सामग्रीं ददाति वयं विश्वविद्यालयप्रकाशनद्वारा तस्य प्रकाशनं कुर्मः इति अत्र मया एकम् अंशम् अत्र उल्लेखं कर्तुम् इच्छामि मम आगमनात् परं मया प्रथमप्रकाशनसमिति आध्यक्षं यदा निरूढं तदा दृष्टं नरेन्द्रारोहणमिति एकं महाकाव्यं केनचित् सुकविना तत् रचितं तस्य प्रकाशनार्थम् अत्र तेन आवेदितम् आसीत् काव्यम् इदं महाकाव्यमिदं 12 सर्गात्मकम् इदानीन्तन अस्माकं यशस्वी प्रधानमन्त्रीणां जीवनचरित्रं तत्र उल्लिखितं तत् दिव्यं भव्यं रचितम् अस्ति तेन कविना अतः एतादृशकाव्यस्य केवलं व्यक्तेः प्रशंसानिमित्तं न अत्र तु यद् अस्ति तत् प्रकाशते इति न्यायेन व्यक्तित्वं माननीय प्रधानमन्त्रिणां यद् अस्ति तत्तु अस्ति एव तत् प्रकाशते सर्वे पश्यन्ति परन्तु काव्यद्वारा किं भवति भाषा प्रयोग
पुनः भारतीयसंस्कृतौ योग्यस्य पूजा करणीया इत्यपि परम्परा काचित् तत्र निर्दिश्यते। सर्वेषां विषये सर्वे महाकाव्यं न लिखन्ति, अतः यत्र वैशिष्ट्यमस्ति, यस्य व्यक्तित्वम् अस्माभिः सर्वैः ज्ञातव्यं, तदर्थम् एतत् साहित्यरूपेण, अभिनवसाहित्यरूपेण अपि प्रकाशितं भविष्यति। इदानीं प्रकाशनाधीनं वर्तते। अतः सामान्यतः यत्किञ्चित् कथापुस्तकं प्रकाशयामः, उपन्यासं प्रकाशयामः, तथा नास्ति। अतः अत्र भाषादृष्ट्या, विषयदृष्ट्या, तत्त्वदृष्ट्या, व्यक्तित्वदृष्ट्या, शिक्षणीयदृष्ट्या सर्वेपि अंशाः अनुसन्धाने अन्तर्भुक्ताः सन्ति। अनन्तरम् अनुसन्धानदृष्ट्यापि कश्चित् इच्छति चेत् व्यक्तित्वविकाससम्बन्धतत्त्वविषये रिसर्च् कर्तुं, तर्हि इदं महाकाव्यम् उदाहरणरूपेण स्वीकर्तुं शक्नोति। अतः एवं सत्यं वक्तुं शक्यते यद् आधुनिक प्राचीनपरम्परायाः आधुनिकसमयप्रभावेण साकं मेलनं, सम्यक् समन्वयः अपि अत्र दृश्यते इति वक्तुं शक्यते भवतां वाक्यप्रबन्धेन। सत्यं। संस्कृतक्षेत्रे कृतभूरिपरिश्रमः भवन्तः, अतः संस्कृतस्य अध्ययनं कया रीत्या विहितः? साधु प्रश्न। मम विद्यार्थी जीवनमनुलक्ष्य कथम् आसीत् इति भवान् ज्ञातुम् इच्छति। समीचीनं। यतोहि गुरवः अस्माकम् अपि प्रेरणारूपाः सन्ति, बहवः छात्राः अपि जिज्ञासवः सन्ति। सत्यम्। अहं मम विद्यारम्भः उत्कलराज्ये मया विद्यारम्भः कृतः। अहं +2 पर्यन्तं, नाम 10वी अनन्तरं +2 विज्ञानस्य छात्रः आसम्। महाविद्यालयतः, आधुनिकमहाविद्यालये यदा अहं प्रविष्टवान्, तत्रत्य आचारविचार व्यवहारादिकं मम, यतोहि अहं ग्रामक्षेत्रतः आगतवान्, नगरे यदा महाविद्यालये प्रविष्टः, एवं किञ्चित् मम कृते अरुचिकरम् आसीत्, परन्तु विज्ञानं पठनीयमिति इच्छा आसीत्, अतः अहं विज्ञानविभागे प्रविष्टवान्। प्रविश्य वर्षद्वयं समापितवान्। तदनन्तरं मम अन्तर्मनसि एवम् आगतम्, अत्र मया अनुवर्तनीयं नास्ति, अहं संस्कृतं पठामि। यतोहि वर्षद्वये अहं आर्ट्स् विभाग अध्यापकानां कक्षामपि यदा समयं प्राप्नोमि गच्छामि स्म। तत् श्रुत्वा मह्यं संस्कृत अध्यापकस्य कक्षां श्रुत्वा मम रुचिः जायते, पुनोपि शृणोमि इति मनसि भवति। तदनन्तरं मया निश्चयः कृतः, अहं विज्ञानं न पठामि, अग्रे संस्कृतं पठामि, येन अस्माकं संस्कृतिं ज्ञातुं शक्नुमः। वस्तुतः तेन अध्यापकेन तदा उक्तं, यदि आत्मनः परिचयः ज्ञातव्यः तर्हि संस्कृतं ज्ञातव्यम्। आत्मनः स्वरूपज्ञानम् आवश्यकं चेत् अहं कीदृशः, मम स्वरूपं कथम् इति ज्ञातव्यं चेत् अवश्यं संस्कृतं पठनीयं भारतीयैः अथवा मानवेन इति तेन तदानीम् उक्तम् आसीत्। 84 वर्षे तद्वाक्यं मम हृदि आसीत्। अन्तिमपरीक्षा अनन्तरम् अहं समाचारपत्रं पश्यामि स्म, अतः दृष्ट्वा तिरुपतिविद्यापीठस्य विज्ञापनम् आसीत्, प्रवेशविज्ञापनं। गृहे अनुक्त्वा अहं गतः, यतः दूरं ते न त्यज्यन्ते, मां गन्तुम् अनुमतिं न दास्यन्ति इति कृत्वा अहं पितरं मातरम् अनुक्त्वा स्वयं गतः। तत्र अहं प्राक्शास्त्रीतः विद्यावारिधिपर्यन्तं तिरुपतिकेन्द्रीयसंस्कृतविद्यापीठे अध्ययनं कृतवान्। शास्त्रीस्तरे मया अद्वैतवेदान्तदर्शनम् ऐच्छिकविषयरूपेण स्वीकृतं। सौभाग्यात् मम गुरवः अपि उत्तमाः, अतः तेषां प्रेरणया यत्किञ्चित् मया मार्गदर्शनं प्राप्य पुनः मया यात्रा अग्रे आरब्धा। तत्र यदा अहं तत्र प्रविष्टः आन्ध्रप्रदेशे, सर्वान् छात्रान् दृष्ट्वा मम मनसि, अहं संस्कृतं एकस्मिन् मासे अभ्यस्तवान्, वक्तुम् आरब्धवान्। अनन्तरम् आङ्ग्लभाषा तु मम आसीदेव, यतोहि अहम् आधुनिकमहाविद्यालये आङ्ग्लमाध्यमेनैव अध्ययनं कृतवान्। अतः हिन्दी तदानीं किञ्चित् ज्ञानम् आसीत्, अतः भाषाविषये मम तथा काठिन्यं न आसीत्। संस्कृतम् अहं झटिति एकमासाभ्यन्तरे, तेलुगुभाषां मासत्रय अभ्यन्तरे ज्ञातवान्, व्यवहारादिकम् आरब्धवान् तेलुगुभाषा। तदनन्तरं मम एवम् आसीत्, अहं कक्षायां यदि प्रतियोगिता भवति, वाग्वर्धिनी सभा भवति, अहम् अवश्यं तत्र भागग्रहणं करोमि। अन्ये छात्राः मम मित्राणि गच्छन्तु वा न वा, अहं तु गच्छेयम्। एवं कृत्वा अहं 6 वर्षपर्यन्तं द बेस्ट् ऑरेटर ऑफ द विद्यापीठ, प्रतिवर्षं फाइनल अवार्ड मम लब्धमासीत्। परन्तु आरम्भे यदा अहं प्रथमवारं प्राक्शास्त्रीस्तरे स्टेज् उपरि गतवान् वाग्वर्धिनी सभां प्रति, मम स्मरणे अस्ति इदानीमपि। यतोहि प्रथमवारं मम भाषणं तत्र संस्कृतभाषया स्वातन्त्र्यदिवस उपलक्ष्य विषयः दत्तः आसीत् कनिष्ठस्तरे। तत्र नियतरूपेण प्रतिसप्ताहं भवति छात्राणां
आत्मविश्वासवर्धनाय भाषणकौशलवर्धनाय। मया तत्र वाक्यत्रयम् उक्तं, पुनः किमपि वक्तुमेव न शक्तः, भीतः, कम्पः आगतः, पुनः अहं प्रत्यागतः। परन्तु अधः ये अध्यापकाः आसन्, गुरवः, बहु सम्यक् उक्तम्, इतोपि सम्यक् वक्तव्यं। परन्तु अहं लज्जितः तदानीं। पुनः द्वितीयवारं द्वितीयसप्ताहे पुनः गतवान्, दशवाक्यानि उक्त्वा आगतवान्। एवं कृत्वा कृत्वा निरन्तरं 6 वर्षाणि बेस्ट् डायरेक्टर् आफ् द विद्यापीठ अथवा सत्रं मया एव लब्धं 6 वर्षपर्यन्तम्। अनन्तरं शास्त्र अध्ययनसन्दर्भे गुरवः यदा पाठयन्ति तत्र सीमितसमयः भवति, 45 मिनिट्। मम इच्छापूर्तिः न भवति, कथं 45 निमेषाः अतीताः इति मम विरक्तिः भवति अन्तः। इतोपि किञ्चित् मया ज्ञातव्यमस्ति, श्रोतव्यमस्ति गुरूणां सकाशात्। अतः एषा काचित् अन्तर्भावना अपि आसीत् मम अध्ययनकाले। अनन्तरं शनिरविवासरविरामः भवति केन्द्रसंस्थाकारणतः अहं गुरुगृहं प्राप्य तत्र किञ्चित् मम या जिज्ञासा, अहं विशेषरूपेण तत्र तेषां सन्निधौ उपविश्य पठामि स्म। एवम् आसीत्। अनन्तरं स्पर्धादिषु, अखिलभारतीयस्पर्धादिषु गणः गच्छति विद्यापीठतः। कश्चित् किमपि प्राप्नोतु वा न वा, मया रिक्तहस्तेन नागन्तव्यम् इति अहं सङ्कल्पं कृत्वा तदनुकूलतया सिद्धतां करोमि। तत्र स्पर्धायां भागग्रहणं कृत्वा विजित्य सर्वदा आगतवान्। एषा भावना तु आसीत्। एवं मम छात्रजीवनस्य अद्यावधिपर्यन्तं यावद् यात्रा विहिता, तत्र एकं तु अवश्यं वर्तते एव, एकं चिन्तनम् आयाति, सर्वथा सारल्यं सञ्चालनकार्येषु, प्रबन्धनकार्येषु नैव। तर्हि काचित् विकटपरिस्थितिः अपि निर्माति एव। अतः विकटस्थितौ किं कुर्वन्ति येन अविरतं कार्यरताः सन्ति इति, तत्र किं कुर्वन्ति, तत्र किम् औषधं गृह्णन्ति? साधु प्रश्नः। प्रथमतः यदि अस्माकम् उपरि किमपि दायित्वं सर्वकारेण दत्तं, गृहेण वा दत्तं, पित्रा दत्तम् अथवा गुरुणा दत्तं, तदानीं तद् दायित्वं सहर्षं स्वीकरणीयं प्रथमं कार्यम्। अपि च कर्तव्यम् एव धर्मः इति भावना मम अस्ति। यदि मम पदमिदमस्ति, दायित्वमिदमस्ति, तर्हि मया राजकार्यमेव मम प्राधान्यं, न तु पितुः कार्यं। प्रथमं राजकार्यम्, अनन्तरं पितुः कार्यम् इति। एतदर्थं स एव जनः सफलः भवति यदा श्रमेण, त्यागेन, धैर्येण, अनुकूलचिन्तनेन च कार्यं सम्पादयति। अपि च यदा श्रमः भवति, त्यागः भवति, धैर्यं भवति, अनुकूलचिन्तनं भवति, तदानीम् एकः मानवः उत्तमरीत्या कार्यं सम्पादयितुं शक्नोति। यदि तितिक्षा अस्ति तर्हि क्लेशः सत्यपि क्लेशे सः विषादोपि प्रसादरूपेण अनुभूयते। अतः तत्र विकटस्थितौ यदि कार्यसंसाधयति, कश्चित् कार्यं करोति, तर्हि तस्यैव अनुसरणं, तस्यैव आदर्शरूपेण अस्माकं समाजे अस्माभिः ग्रहणं करणीयम्। अतः तत्र विपत्तिसमये धैर्यच्युतिः न भवेत्, उत्कर्षप्राप्तिसमये अति उत्साहः अपि न स्यात्। अतः तथा सन्तुलनं, व्यक्तित्वसन्तुलनपूर्वकं मानसः सन्तुलनं कृत्वा कार्यं सम्पादनीयं भवति। मया तु शिष्टैः सह कार्यं कृतं, विद्युद्भिः सह कार्यं कृतं, प्रशासकैः सह कार्यं कृतं, किमुच्यते एरोक्रास्ट प्रशासनिक अधिकारिणः ये भवन्ति भारतसर्वकारस्य, तैः सह अपि कार्यं कृतं, पुनः परिचारकेण सह अपि कार्यं कृतम्। अतः विविधस्तरेषु विद्यमानैः जनैः सह यदा वयं कार्यं कुर्मः, तदानीं तु सन्तुलनम् आवश्यकं भवति। अतः मया मम जीवने 32 वर्षयात्रायां कुत्रापि काठिन्यं न अनुभूतं, दुःखं न अनुभूतं। कदाचित् विफलता लब्धा, सर्वत्र मम सफलता अस्ति इति न अहं वदामि। तथापि अहं कदाचित् निरुत्साहितः न, कदाचित् कार्यं न स्थगितवान्, कदाचित् कार्यविमुखः अपि न अभवत्। इतोपि अग्रे कार्यं करणीयम् इति मम सर्वदा चिन्तनम् अस्ति। अतः अत्र औषधिरूपेण एव मन्त्राः सन्ति। यद् भवद्भिः उक्तं तावद् मन्त्राः वयमपि स्मरामः। गुरवः एवमेव वर्तते, आकृतिः गुणान् कथयन्ति, तथैव अक्षराणि व्यक्तित्वम् आख्यान्ति। अतः केचन प्रश्नाः सन्ति, तत्र स्फुटम् आवश्यकं किं वा अनावश्यकम् इति एव उत्तरं देयं, येन अस्माकं कृते अपि
संक्षिप्तरूपेण प्रेरणा किं वा आदर्शः अपि स्यात्। जीवने गुरुः आवश्यकः, जीवनलक्ष्यम् आवश्यकं, प्रगतिमिच्छति चेत् प्रयतनम् आवश्यकं, त्यागभावना आवश्यकं, कार्यालये क्रोधः न आवश्यकं, कार्यदक्षतायां शान्तस्वभावः आवश्यकं, छात्रेषु ज्ञानाविर्भावाय धैर्यम् आवश्यकं, परमात्मनि श्रद्धा आवश्यकं, अहितकरं प्रति प्रतिशोधः अनावश्यकं, इदं मम न तव अनावश्यकं, सत्यां प्रगतौ अपि अभ्यासः आवश्यकं, उत्तमप्रबन्धे सद्गुणाः। आवश्यकं। धन्यवादाः अत्र भवतां। स्वागतं। पुनश्च गुरवः, छात्राणां या जिज्ञासाः वर्तन्ते ताः अधिकृत्य केचन प्रश्नाः सन्ति। यद् गणितक्षेत्रे, विज्ञानक्षेत्रे, यान्त्रिकीक्षेत्रे, अभियान्त्रिकीक्षेत्रे सर्वत्र छात्राणाम् आकर्षणं तु अधिकमेव, न तावद् संस्कृतक्षेत्रेषु वर्तते। तर्हि संस्कृते के वृत्त्यवसराः सन्ति इति कृपया प्रकाशम् आनयन्तु, येन छात्राः अपि संस्कृत अध्ययनानन्तरम् अधिकाधिकं संस्कृताभिमुखाः स्युः, अपि च संस्कृते वृत्ति अवसरान् ज्ञात्वा ते जनाः अपि संस्कृते रुचिकराः भविष्यन्ति। साधु प्रश्नः। यतोहि सर्वस्यापि जीवस्य उदरचिन्ता भवत्येव, अतः जीविका अपेक्षते एव इति तु वयम् अङ्गीकुर्मः। संस्कृतक्षेत्रविषये यदा चिन्तयामः, संस्कृत अध्ययनपरिसरविषये यदा चिन्तयामः, तत्र प्रथमं मतद्वयं दृश्यते। एकं तु संस्कृतं यः पठति केवलम् अध्यापनपरम्परायामेव तस्य अवसरः, अन्यत्र अवसरः नास्ति इति एकं चिन्तनमस्ति। इदं चिन्तनं पूर्णरूपेण दुष्टमिति न वदामि, परन्तु इदं चिन्तनं सर्वात्मना सत्यं न। यतोहि संस्कृतं यः पठति सः सर्वेषु क्षेत्रेषु कार्यं कर्तुं शक्नोति। अद्यत्वे तथा अवसरः जातः। संस्कृतं नाम केवलं कण्ठस्थीकरणं, तस्य परीक्षालेखनं, मौखिकपरीक्षा प्रदेया इति कक्षायां केवलं बोधनमिति न। संस्कृतम् अद्यत्वे आधुनिकसमयानुसारेण संस्कृतं टेक्नालजि, संस्कृतं विज्ञानं, संस्कृतम् आधुनिकविषयेन सह संस्कृतस्य सम्बन्धः, एतादृशविषयाणां यदा वयम् अध्ययने क्रमे आनयामः, अध्यापनक्रमे आनयामः, पाठ्यक्रमे यदा वयं स्थापयामः, जीविकासम्पादन अनुकूलपाठ्यक्रमनिर्माणं यदा कुर्मः, तदानीं तादृशपाठ्यक्रमाणां सञ्चालने छात्राणां संख्यावृद्धिः भविष्यति, तत्र वृत्ति अवसराः भविष्यन्ति। तर्हि वृत्तिः कुत्र भविष्यति? शिक्षकता तु अस्ति एव, तत्र संशयः नास्ति। विद्यालयस्तरे भवतु, महाविद्यालयस्तरे भवतु, विश्वविद्यालयस्तरे भवतु, परन्तु एकः संस्कृतज्ञः वैज्ञानिकः अपि भवितुम् अर्हति, सैण्टिस्ट् भवितुम् अर्हति। अस्माकं प्राचीनसाहित्यपरम्परां यदि कश्चित् सम्यक् अवगच्छति, तत्र विद्यमानशिल्पविज्ञानं भवतु, कलाविज्ञानं भवतु, संस्कृतिविज्ञानं भवतु, समाजविज्ञानं भवतु, धर्मविज्ञानं भवतु, दर्शनं वा भवतु, तत् एकैकस्मिन्नपि विषये यदि सः किञ्चित् सूक्ष्मदृष्ट्या चिन्तनं करोति, तस्य उपयोगः आधुनिकक्षेत्रे च करोति चेत् वृत्तेः सुमहान् अवसरः अस्ति। एतस्य उदाहरणानि अपि सन्ति। संस्कृतं ये पठन्ति ते इदानीम् IIT मध्ये अपि कार्यं कुर्वन्तः सन्ति। संस्कृतं ये पठन्ति सिविल् परीक्षायामपि कृतकार्याः सन्तः, प्रशासनिकसेवायां सन्ति। संस्कृतं ये पठितवन्तः अथवा पठन्तः सन्ति, तेषां पुलिस् आरक्षणादि कार्येषु गन्तुं ते शक्नुवन्ति। संस्कृतं ये पठन्ति तत्र आयुर्वेदक्षेत्रे अपि कार्यं कर्तुं शक्नुवन्ति। संस्कृतं ये पठन्ति ते योगक्षेत्रे अपि कार्यं कर्तुं शक्नुवन्ति। केवलं शिक्षकता करणीयमिति न, सः कालः गतः। इदानीं तु समयस्य प्रवाहः यथा अस्ति, तेन प्रवाहेण अस्माकं गतिः स्यात्। वृत्त्यवसरं सुमहान् वर्तते। अपि च लेखनदृष्ट्या यदि चिन्तयामः, अनेकाः विशिष्टपत्रिकाः भवन्ति, राष्ट्रस्तरीयपत्रिकाः। तत्रापि स्तम्भलेखनादिकं यदि कस्यचित् विद्यार्थिनः लेखनकौशलम् उत्तमं वर्तते, सः तत्र स्तम्भलेखनं करोति चेत् वृत्तिः भवति, एक्सिक्यूटिव् रूपेण कार्यं कर्तुं शक्नोति। सर्वकारक्षेत्रेपि मोरल् अड्वैजर् रूपेण अपि कार्यं कर्तुम् अवसरः वर्तते। अतः कार्यमेकं नाम तत्त्वमेकं, तस्य प्रयोजनानि अनेकानि सन्ति। अतः संस्कृत अध्ययनम् एकं कार्यं, तस्य वृत्त्यवसराः अनेके सन्ति, न सन्ति इति तु न। अतः अस्मिन् विषये जागरूकता अपेक्षते समाजे, छात्रेषु,
तदानीमेव अस्माकं संस्कृतक्षेत्रं प्रति छात्राणाम् आकर्षणं भविष्यति। विज्ञानविषये मया किमर्थम् उक्तम् इत्युक्ते यथा रामायणसमये रामसेतुबन्धः भवतु वा पुष्पकविमाननिर्माणं भवतु वा तदानीं तत्सर्वम् अनन्तरं रसायनविज्ञानविषये भवतु वा खगोलविज्ञानं भवतु वा सर्वं तु अस्माकं संस्कृतशास्त्रे एव अन्तर्निहितं वर्तते। भारतीयविज्ञानपरम्परा तत्रैव अन्तर्निहिता वर्तते। तर्हि कीदृशं तत्तत्त्वम् अस्ति इति अस्माभिः प्रदर्शनीयं वर्तते। प्रयोगः तस्य प्रदर्शनीयः। वयं केवलं सैद्धान्तिकदृष्ट्या पाठयित्वा गच्छामः चेत् तस्य प्रायोगिकपक्षं न वदामश्चेत् तदानीं न भवति। अद्य योगः विश्वप्रसिद्धः जातः। योगदर्शनरूपेण सर्वे जानन्ति। महर्षिपतञ्जलिना कृतं योगदर्शनं, परन्तु योगदर्शनस्य प्रायोगिकपक्षस्य यदा प्रचारः अभवत् इदानीं विश्वे तत्र विज्ञानरूपेण ग्रहणं जातं। एतादृशजागरूकतायाः आवश्यकता अस्ति। एतादृशी दृष्टिं यदा संरक्ष्य अभ्यासः भवति चेत् तदा सुलभता भवति इति एव वक्तुं शक्यते वा? अवश्यं। छात्राणां कृते कोऽपि उपदेशः अयं दातुम् इच्छन्ति चेत्? छात्राणां कृते मया एतद् वक्तुं शक्यते। कदाचित् अस्माकं संस्कृत अध्ययनार्थं ये छात्राः आगच्छन्ति, कश्चित् साहित्ये प्रविशति, ज्योतिषे प्रविशति, सः चिन्तयति किं मया साहित्यमात्रं ज्ञातं, मया ज्योतिषमात्रं पठनीयम् इति न, सर्वेण सर्वं ज्ञातव्यम् इति प्रथमं तस्य प्रेरणा स्यात्, तस्य कृते उपदेशः स्यात्। यदि अद्यत्वे प्रतियोगितायाः समयः वर्तते, केवलं साहित्यम् अधीत्य कश्चित् नेट् परीक्षाम् उत्तीर्णः भवितुं नार्हति, केवलं व्याकरणं ज्ञात्वा नेट् परीक्षां कृतकार्यं भवितुं न भवति। प्रतियोगितापरीक्षायाः सिविल् परीक्षायाम् अपि तत्र संस्कृतं मुख्यविषयरूपेण अपि स्वीकृत्य सिविल् परीक्षायाम् अस्माकं छात्राः कृतकार्याः सन्ति। अतः तत्र सर्वं शास्त्रम् अस्माभिः ज्ञातव्यं। यत् शास्त्रम् ऐच्छिकरूपेण स्वीकृतं तत्र सम्यक् तलस्पर्शिज्ञानं स्यात्। अन्येषु शास्त्रेषु आपाततो वा ज्ञानं भवेत्, पल्लवग्राहिपाण्डित्यं वा भवेत्, रेफरेन्स् नालेज् वा भवेत्, तदानीमेव सफलता लभ्यते। अतः यो मनोभावः वर्तते छात्रस्य, अहं तु बहुभ्यः छात्रेभ्यः मया श्रूयते, यदा अहं पृच्छामि बालकः भवान् किं पठितवान्? व्याकरणं। तर्हि न्यायव्याप्तेः लक्षणं किञ्चित् अस्ति, तत् किञ्चित् वदत्। गुरुजी मैंने व्याकरण पढ़ा है, न्याय नहीं पढ़ा है। परन्तु इदं तु उत्तरम् असमीचीनम्। एवं बहुधा भवन्तः पृच्छन्तु ज्ञास्यन्ति, इदानीमपि छात्राः तथा वदिष्यन्ति। अतः तादृशं मानसं परिवर्तनीयम् इत्येव मम छात्राणां कृते, गुरूणां कृते। अतः सर्वशास्त्रेषु गतिः अवश्यं लभ्या एव। एकस्मिन् शास्त्रे विशेषगतिः, विशेषप्रतिपत्तिनिमित्तं तत् शास्त्रं सम्यक् अस्ति। जीवने किं लक्ष्यं रक्षितम् अत्र भवद्भिः? अन्यच्च तद् लक्ष्यं प्राप्तं न वा? उत्तमः प्रश्नः, परन्तु अयं प्रश्नः किञ्चित् समस्यायां पातयति। एवं वा? यतोहि शास्त्रे लक्ष्यं सामान्यतया शास्त्रोक्तदृष्ट्या एकमेव, पारमार्थिकं दुःखनिवृत्ति सुखप्राप्ति। परन्तु व्यवहारे लक्ष्यं भिन्नं भिन्नं वर्तते। परन्तु विद्यार्थीजीवने, शिक्षकस्य जीवने किं लक्ष्यं स्यात् इत्युक्ते सः स्वाधीतस्य शास्त्रस्य सम्यक् संक्रमणं कुर्यात्, सम्यक् तस्य प्रचारप्रसारः कथं स्यात्, पुनः तस्मिन् शास्त्रे संख्यावृद्धिः, वंशवृद्धिः कथं स्यात् तद्विषये चिन्तनीयं भवति। पुनः तत्र विद्यमान आधुनिकं चिन्तनं, मनोवैज्ञानिकं चिन्तनं किमस्ति इति तस्मिन् विषयेपि अनुसन्धानादि कार्यविषये प्रेरणा करणीयं। बहुविषयकचिन्तनं तस्मिन् शास्त्रे किमस्ति इति उद्भावनीयम्। अन्तर्विषयकचिन्तनं किमस्ति, अहमेतत् सर्वम् अनुसन्धानदृष्ट्या, एतत् सर्वं शिक्षायाः लक्ष्यं वर्तते। उत्तम अनुसन्धानकार्यमपि लक्ष्यम्, उत्तमशिक्षकः भवेत् इति कश्चित् तदपि लक्ष्यम्, उत्तम रूपेण विद्यायाः सन्मार्गविषये उपदेशकरणमपि एकं लक्ष्यम्। अतः लक्ष्यानि भिन्नभिन्नानि, परन्तु व्यावहारिकदृष्ट्या अनेकधा वर्तते। परन्तु पदप्राप्ति अपि लक्ष्यम्, अद्यत्वे कलौ पदप्राप्ति अपि लक्ष्यं, येन केन प्रकारेण प्रसिद्धो पुरुषो भवेयम् इति कलौ विद्यमानानाम् अस्माकं चिन्तनं बहूनां तथा अस्ति। परन्तु तथा न भवेत्। पदप्राप्ति इच्छा स्यात्, परन्तु सन्मार्गेण गत्वा करणीयम्। यदि अस्ति तर्हि समीचीनं, नास्ति चेत् निराशा न करणीया इत्येव मम
अत्र कथनं। शास्त्रोपदेशमपि तत्र किञ्चित् अनुसन्धेयमिति एव अत्र भाति। एवं च विषये महत्वाकाङ्क्षा न स्यात्। अन्तिमः प्रश्नः एतादृशः एव गुरुः। सहायकाचार्यतः कुलपतिपदं प्राप्तवन्तः, तावन्तो परिश्रमः, परन्तु तत्र एवमेव प्रश्नः जायते यद् जीवने उन्नतौ केवलं ज्ञानस्य आवश्यकता वर्तते किं वा विनम्रता, सेवा इत्यादि गुणानाम् अपि तत्र अपेक्षा वर्तते एव। किम् अत्र चिन्तयन्ति? तत्र आत्मविकासाय आत्मकल्याणगुणानाम् आवश्यकता अस्ति, व्यक्तित्वविकासाय आत्मकल्याणगुणानाम् आवश्यकता अस्ति। यदा वयम् उन्नतं पदं गच्छामः तत्र बहूनि कारणानि भवन्ति। एकं तेन जनेन कृत स्वकर्म, तेन जनेन कृत सत्सङ्कल्पः, पुनः किञ्चित् पारिपार्श्विकं कारणानि भवन्ति, अन्येषाम् अभिप्रेरणं, पुनः केवलं ज्ञानं न, ज्ञानेन सह व्यवहारपक्षः अपि सुदृढः स्यात्। व्यवहारपक्षः सुदृढः स्यात्, स्वार्थनिष्ठः स व्यवहारपक्षः न स्यात्। व्यवहारपक्षः सर्वदा सुदृढः स्यात् सर्वैः सह, तदानीमेव अस्माकं व्यक्तित्वस्य परिप्रकाशः भवति। अन्यथा मम इदानीं भवत् समीपे कार्यमस्ति, अहं भवन्तं बहु किमपि प्रशंस्य कार्यं साधितवान्, मम कार्यं सम्पन्नं, पुनः एषः कः इति अहं यदि नाभिजानामि तर्हि मम व्यक्तित्वं तत्र आदर्शरूपं न भवति। अतः ज्ञानेन सह व्यवहारस्य, विनयस्य, निरहङ्कारभावस्य, नाम आत्मकल्याणगुणानामेव आवश्यकता अस्ति, न तु अहितगुणानाम्। अधुना स्मर्यते यद् ज्ञानं भारः क्रियां विना एवम् इति एव सत्यं बृहदि करोति एव। एवमेवं बृहति मध्ये अस्ति। तत्र जीवनस्य अत्यन्तं सर्वश्रेष्ठं दुःखम् इति यदि कमपि पृच्छामः, मनोवैज्ञानिकाः जनाः इदमेव उत्तरं दास्यन्ति। किमिति? यस्य व्यक्तेः समीपे, यस्य पुरुषस्य समीपे या प्रतिभा अस्ति तस्याः प्रतिभायाः उपयोगः यदि सम्यक् न भवति तदेव तस्य जीवनस्य महद्दुःखम्। सत्यम्। एतद् मनोवैज्ञानिकम् उत्तरं मया। अधुना झटिति प्रश्नाः आरभ्यन्ते। शीघ्रतया एकेन वाक्येन किं वा एकेन शब्देन एव उत्तरं दातुं शक्यते। अत्र भवन्तः कं गुरुं मन्यन्ते? शास्त्रगुरुम् आचार्यकुटुम्बशास्त्री महोदय। शिक्षकः कीदृशः स्यात्? आदर्शभूतः स्यात्। छात्रः कीदृशः स्यात्? विनीतः स्यात्। कुलपतिः कीदृशः स्यात्? समदृष्टिवान् स्यात्। मित्रेण चक्षुषा पश्येम इति वदति। कः धर्मः? कर्तव्यमेव धर्मः। कः आराध्यदेवः? विष्णुः। प्रियः विश्वविद्यालयः? संस्कृतविश्वविद्यालयः। नामधेयं वक्तुं शक्यते? सर्वोपि संस्कृतविश्वविद्यालयः, तथा चेत् केन्द्रीयसंस्कृतविश्वविद्यालयः। प्रियः शिक्षकः? आचार्य वेम्पटिकुटुम्बशास्त्री। संस्कृते बह्व्यः शाखाः, का च रोचते? दर्शनशाखा, पुराणशाखा, धर्म। उत्तमः गुणः? विनयः उत्तमः गुणः। प्रियः कविः? कालिदासः। प्रियं पुस्तकं? रघुवंश। प्रियं शास्त्रं? वेदान्तशास्त्रम्। शास्त्रेभ्यः प्रियं पात्रम्? आचार्य शङ्करः। जीवने ध्येयवाक्यं? क्रिया केवलम् उत्तरम्। धन्यवादः गुरवः। स्वागतम्। सुन्दराणि उत्तराणि दत्तानि, अपि च अस्माकं समाधानमपि प्रदत्तं। पुनः अहम् अभिवादनं कुर्वे। जय सोमनाथ। जय सोमनाथ। भवतः कृते अशेष धन्यवादाः। प्रवर्तताम् इयं साक्षात्कारधारा इति कामयमानः।